नमस्सर्वेभ्यः अस्माकं न्यायवर्गे कृतं सर्वेषां स्वागतं। पूर्वस्मिन् वर्गे गुणस्य विभागः कर्मणः विभागः अस्माभिः दृष्टः। इदानीं ततः अग्रे सामान्यप्रभेदाः। सामान्यं परम् अपरं चेति द्विविधं सामान्यं। तर्हि सामान्यस्य विभागद्वयं परम् अपरम् इति। तर्कसङ्ग्रहदीपिकायां सामान्यं विभजते। परम् इति परम् अधिकदेशवृत्ति, अपरं न्यूनदेशवृत्तिः। सामान्यादि चतुष्टये जातिः नास्ति। ओके, तर्हि अत्र किमुक्तम् इति चेत् अत्र सामान्यस्य विभागः परम् अपरम् इति अत्र उक्तमस्ति। सामान्यः इत्युक्ते जातिः इति अर्थः। सामान्यः इत्युक्ते जातिः, समानानां भावः सामान्यम् इत्युक्ते तत्र यः धर्मः बहुषु वर्तते तत्र सामान्यस्य लक्षणं नित्यत्वे सति अनेकसमवेतत्वं सामान्यस्य लक्षणं। तर्हि सामान्यं जातिः वस्तुतः नित्या, जातेः नाशः न भवति। यद्यपि घटस्य नाशः भवति परन्तु घटत्वस्य नाशः न भवति, यतोहि अत्र नास्ति चेत् अन्यत्र अस्ति। अतः घटत्वं सर्वदा भवति, नित्यमस्ति, अनेकेषु वर्तते। अनेकेषु जातिः व्यक्तौ समवायसम्बन्धेन वर्तते। जातिव्यक्त्योः समवायसम्बन्धः, अतः अनेकसमवेतत्वं सामान्यस्य लक्षणम्। यथा सकलासु व्यक्तिषु अयं गौः अयं गौः अयं गौः इति समान आकार प्रतीतिः वर्तते खलु। एका गौः अस्माभिः दृष्टा, तदानीं यदा वयं पश्यामः तदानीं तस्य आकारः, अवयवविशेषः एतेषां सर्वेषाम् अस्माकं ज्ञानं भवति। तदनन्तरं कुत्रचित् वयं गां पश्यामः चेत् अयं गौः अथवा इयं गौः इति अस्माकं ज्ञानं भवति। तदर्थं तत्र किम् अपेक्षितम् इति चेत् आकारविशेषाः, अवयवाः, अवयवविशेषाः, एतत् सर्वम् अत्र सामान्यं जातिः इति वयं वदामः। यत्र इत्युक्ते तत्र अनेकासु व्यक्तिषु एव अत्र सामान्यं भवति। तर्हि यथा आकाशः वर्तते, आकाशत्वम् इति वयं न वदामः। यत्र एकव्यक्तिवृत्तिः वर्तते तत्र जातिः न भवति। यथा आकाशादिषु आकाशः इत्यादिषु जातिः नास्ति। आकाशः एकः एव अस्ति भगिनि, अतः तत्र जातिः नास्ति वा? आमाम्, एकव्यक्तिवृत्ति, एकव्यक्तिवृत्ति इति उक्तं खलु, तदेव तत्र एकः एव अस्ति इति कृत्वा जातिः नास्ति। तर्हि सामान्यस्य विभागः तत्र परम् अपरम् इत्यत्र उक्तमस्ति। यथा वयं पश्यामः अत्र सत्ता इति जातिः, सत्ता इत्युक्ते अस्तित्वं, सत्ता इति जातिः द्रव्ये गुणे कर्मणि वर्तते, सर्वत्र वर्तते। द्रव्यत्वम् इति वयं वदामः चेत् तत्र द्रव्यत्वं तु केवलं द्रव्येषु एव वर्तते, गुणे कर्मणि न वर्तते। अतः सत्ता बहुत्र वर्तते, द्रव्यत्वं कुत्रचित् वर्तते इति कृत्वा सत्ताजातिः पराजातिः, द्रव्यत्वं तु अपरजातिः अस्ति। एवमेव तत्र गुणत्वम् अथवा कर्मत्वं सर्वत्र न वर्तते, परन्तु सत्ताजातिः सर्वत्र वर्तते। इदानीं पुनः द्रव्यत्वस्य अपेक्षया इदानीं घटत्वं पटत्वं, घटः पटः इति यदा वयं पश्यामः चेत् द्रव्यत्वम् इति धर्मः सर्वेषु द्रव्येषु वर्तते। पृथ्व्यप् तेजो वाय आकाशकालदिगात्मा मनांसि सर्वत्र वर्तते। तर्हि अयं घटः इत्यत्र घटत्वम् इति धर्मः केवलं घटेषु एव वर्तते। अतः अधिकदेशवृत्तिः परं सामान्यं, न्यूनदेशवृत्तिः अपरं सामान्यं। वृत्तिः इत्युक्ते वर्तते इत्यर्थः।
अधिकदेशेषु वर्तते इति कृत्वा परं सामान्यं, न्यूनदेशेषु वर्तते इति कृत्वा परं सामान्यम् इत्युक्ते सापेक्षिकम्। इत्युक्ते इदानीं द्रव्यत्वम् अपरम् आसीत् सत्ता अपेक्षया, द्रव्यत्वं घटत्व अपेक्षया पराजातिः इति तत्र सापेक्षिकम् अस्ति इति तत्र परम् अपरं। सापेक्षिकम् इत्युक्ते किम् अस्ति भगिनि? सापेक्षिकम् इत्युक्ते इदानीं द्रव्यत्वं कम्पेरिटिव्लि द्रव्यत्वं सर्वदा अपरं जाति एव इति न। इदानीं घटत्वपटत्व इत्येतेषां विषये तु द्रव्यत्वं न केवलं घटे पटे वर्तते, सर्वत्र सर्वेषु द्रव्येषु वर्तते, परन्तु घटत्वम् इति जातिः केवलं घटे वर्तते, पटे घटत्वं नास्ति। अतः द्रव्यत्वम् इति अधिकदेशवृत्तिः वर्तते, घटत्वम् इति न्यूनदेशवृत्तिः वर्तते। अतः घटत्वं पराजातिः, द्रव्यत्वम् अपराजातिः। परन्तु सत्ता इति वयं जातिं पश्यामः चेत् सत्ता इति सर्वत्र वर्तते, अस्तित्वम् इति सर्वत्र वर्तते, गुणेषु कर्मणि सर्वत्र वर्तते। परन्तु द्रव्यत्वम् इति तु केवलं द्रव्येषु वर्तते, गुणेषु कर्मसु न वर्तते इति कृत्वा द्रव्यत्वम् अपराजातिः तस्मिन् प्रसङ्गे। इत्युक्ते यं स्वीकृत्य वयं तुलनां कुर्मः तदाधारीकृत्य किमपि परं जाति, किमपि पराजाति, किमपि अपराजाति इति भवति। तर्हि ओके, तर्हि इदानीम् अग्रे परमपरम् इति स्पष्टम् इत्युक्ते सा आपेक्षिकम् अस्ति। परत्वम् अपरत्वम् इति आपेक्षिकम् अस्ति। सर्वदा किमपि परम् अस्ति चेत् सर्वदा परमेव भवति इति न, कदाचित् अपरं भवति, कदाचित् परमपि भवति। अतः एव परापरम् इत्युक्ते सत्ता इति जातिः सर्वदा पराजाति एव। सा जाति कदापि अपराजाति न भवति, यतोहि सर्वेषु वर्तते इति कृत्वा सत्ता जाति पराजातिः। इदानीं द्रव्यत्वम् इति जातिः परापराजातिः। द्रव्यत्वम् इति जातिः परापराजातिः इत्युक्ते सत्ता अपेक्षया द्रव्यत्वम् अपराजातिः, परन्तु घटत्वस्य अपेक्षया द्रव्यत्वं पराजातिः। अतः द्रव्यत्वं कर्मत्वं गुणत्वम् इत्यादिकं परापरम् इति एका श्रेणी। इदानीं घटत्वं पटत्वम् इत्यादि वयं पश्यामः चेत् ते तु सर्वदा अपराजातिः एव। घटत्वं पटत्वं कदापि घटत्वं पटत्वं कदापि पराजातिः न भवति, सर्वदा अपराजातिः एव। अतः त्रयः विभागाः इति वक्तुं शक्नुमः। वस्तुतः इतोपि प्रौढरीत्या पश्यामः चेत् त्रयः विभागाः इति द्रष्टुं शक्नुमः, पराजातिः, अपराजातिः, परापरजातिः इति। अस्तु अस्तु अस्तु, परापरजातिः। ओके, तर्हि इदानीम् अग्रे वयं गच्छामः चेत् इदानीम् अग्रिम अपि च तत्र किम् उक्तम् इति चेत् सामान्यादिचतुष्टये जातिः नास्ति। इत्युक्ते तदनन्तरं तत्र किम् उक्तमस्ति, सामान्यादिचतुष्टये नास्ति। जातिः इति तु केवलं द्रव्ये गुणे कर्मणि एव भवति, अन्येषु न भवति। इत्युक्ते सामान्यादिषु जातिः नास्ति, इत्युक्ते सामान्ये जातौ जातिः नास्ति। अनन्तरं सामान्यगुणकर्म, सामान्यविशेषसमवायभावः, सामान्यविशेषसमवायभावः, एतेषु अपि जातिः नास्ति। तर्हि केवलं द्रव्ये गुणे कर्मणि एव तत्र जातिः वर्तते। इदानीम् अग्रे वयं गच्छामः चेत् नित्यद्रव्यवृत्तयः विशेषाः तु अनन्ताः एव। तर्हि इदानीम् अत्र अग्रे तत्र नित्य द्रव्यस्य विषये चर्चा अस्ति। अत्र दीपिकायां विशेषं विभजते नित्य इति पृथ्व्यादिचतुष्टयपरमाणवः आकाशादिपञ्चकं च नित्यद्रव्याणि। इत्युक्ते अत्र विशेषः इति एकः पदार्थः स्वीकृतः अस्ति।
इदानीम् अत्र किञ्चित् द्रव्यम् अस्ति द्रव्ये यथा अत्र घटः इति एकं द्रव्यम् अस्ति घटे अवयवाः सन्ति इदानीम् अत्र मम पुरतः एकः घटः अस्ति अन्यत्र अन्यः घटः अस्ति अत्र यः घटः अस्ति नीलः घटः तत्र पीतः घटः नीलः घटः पीतघटात् पृथक् पीतघटात् भिन्नः इति व्यवहारः अस्ति किमर्थम् एतादृशव्यवहारः इति चेत् घटे ये अवयवाः नीलघटे ये अवयवाः सन्ति ते अवयवाः पीतघटात् भिन्नाः सन्ति अतः तत्र भेदः कथं भवति इति वयं ज्ञातुं शक्नुमः परन्तु यत्र यथा परमाणुः इति वयं वदामः परमाणुः इत्युक्ते यत्र अवयवानां विभागः कृत्वा अन्ततो यद् वयं प्राप्नुमः तत्र परमाणवः इति वदामः परमाणुषु अवयवाः न सन्ति तर्हि इदानीं मम पुरतः तत्र पार्थिवपरमाणुः वर्तते पार्थिवपरमाणुः जलपरमाणुतः भिन्नः इति व्यवहर्तव्यं चेत् तत्र अवयवविशेषाः न सन्ति अवयवविशेषात् पार्थिवपरमाणुः जलपरमाणुतः भिन्नः इति वक्तुं न शक्नुमः अवयवविशेषाः न सन्ति तर्हि कथं भेदव्यवहारः भवति इति चेत् तत्र विशेषः इति पदार्थः नैयायिकैः विशेषः इति पदार्थः स्वीकृतः तर्हि घटपटादयः ये यानि घटपटादीनि द्रव्याणि यानि सन्ति तानि सर्वाणि अनित्यद्रव्याणि तत्र सर्वत्र स्वस्व अवयवैः परस्परं भेदं सम्पादयितुं शक्नुमः परन्तु परमाणुषु एतादृशभेदव्यवहारः न शक्यते तत्र विशेषः इति पदार्थः स्वीकृतः अतः विशेषः इति पदार्थः तत्र पार्थिवपरमाणुषु जलीयपरमाणुषु तेजस्वीयपरमाणुषु वायवीयपरमाणुषु भवति चतुर्षु परमाणुषु भवति अनन्तरं नित्यपदार्थेषु यथा आकाशकालदिगात्मा मनः इत्येतेषु अपि विशेषः इति पदार्थः अस्ति इदानीं मम पुरतः परमाणु ए इति अस्ति चेत् अनन्तरं परमाणु ए इत्यत्र क इति विशेषः वर्तते परमाणु बि इत्यत्र प इति विशेषः वर्तते अतः परमाणु ए परमाणु बीतः भिन्नः किमर्थम् इति चेत् तत्र क इति विशेषः वर्तते इति कृत्वा परमाणु ए परमाणु बीतः भिन्नः इति व्यवहर्तुं शक्यते तर्हि अत्र वदतु तर्हि अत्र नित्यद्रव्यस्य अत्र तर्हि विशेषः इति पदार्थः नित्यद्रव्येषु यथा परमाणुषु पृथ्व्यादिचतुष्टयपरमाणवः ये सन्ति तत्र विशेषः इति पदार्थः वर्तते आकाशादिपञ्चकं तत्रापि विशेषः इति पदार्थः वर्तते इत्युक्ते नित्यद्रव्येषु नित्यद्रव्यवृत्तिः इत्युक्ते नित्यद्रव्ये वर्तते विशेषः इति पदार्थः नित्यद्रव्यवृत्तिः तर्हि नित्यद्रव्याणि कानि नित्यद्रव्यस्य लक्षणं किं नित्यत्वस्य लक्षणं किम् इति चेत् तत्र ध्वंसभिन्नत्वे सति ध्वंस अप्रतियोगित्वं नित्यत्वम् इति वदामः ध्वंसभिन्नत्वे सति ध्वंस अप्रतियोगित्वं नित्यत्वं तर्हि प्रतियोगी नाम यस्य अभावः स प्रतियोगी इदानीं घटाभावः इति वदामः चेत् घटाभावस्य प्रतियोगी घटः तर्हि घटः ध्वस्तः इति वयं वदामः चेत् तर्हि घटस्य अभावः इति अर्थः घटः नष्टः चेत् घटाभावः इति अर्थः अत्र घटः प्रतियोगी भवति घटाभावस्य प्रतियोगी घटः तर्हि घटादयः ये सन्ति ते अनित्यपदार्थाः आकाशादयः तु न नश्यन्ति खलु तर्हि अत्र ध्वंस अभावस्य अप्रतियोगित्वम् एव इदानीं घटाभावस्य
प्रतियोगी घटः, अप्रतियोगी आकाशः कालः इत्यादयः। अतः तत्र नित्यस्य लक्षणम् अस्ति ध्वंसभिन्नत्व अभावभिन्नत्वे सति ध्वंस अप्रतियोगित्वं नित्यत्वम् इति नित्यत्वस्य अत्र लक्षणं दत्तमस्ति। आकाशादिषु नित्यलक्षणस्य समन्वयः भवति, यतोहि यत्र कुत्रापि ध्वंसः भवति तस्य अप्रतियोगी एव भवति आकाशादयः नित्यपदार्थः परमाणवः इति सर्वे। यत्र कुत्रापि कस्यचित् अभावः अस्ति तस्य अप्रतियोगी भवति आकाशादयः। तर्हि अभावस्य नाशः कदापि न भवति। अभावः इति पदार्थः अपि नित्यपदार्थः, अभावस्य नाशः कदापि न भवति। इदानीं तत्र ध्वंसस्य अप्रतियोगी ध्वंसः अपि भवति। ध्वंसस्य, यतोहि ध्वंसः इति पदार्थः अपि नित्यपदार्थः, अतः यथा ध्वंसस्य अप्रतियोगी आकाशादयः अपि च परमाणवः सन्ति, तथैव ध्वंसस्य अप्रतियोगी ध्वंसः अपि भवति। अतः अहं केवलं लक्षणं ध्वंस अप्रतियोगित्वं नित्यत्वम् इति वयं वदामः चेत् ध्वंस अप्रतियोगित्वं ध्वंसे अपि भवति। अतः नित्यस्य लक्षणं ध्वंसे अपि अतिव्याप्तं भवति इति कृत्वा ध्वंसभिन्नत्वम् इति अपि मया दातव्यम् इति पदं दातव्यं। ध्वंसभिन्नत्वे सति ध्वंस अप्रतियोगित्वम् इति वयं वदामः चेत् तदानीं ध्वंसे अतिव्याप्तिः नास्ति, यतोहि ध्वंसः तु ध्वंसः अस्ति, ध्वंसभेदः ध्वंसे नास्ति इति कृत्वा अतिव्याप्तिः निवारिता भवति। केवलं ध्वंसभिन्नत्वम् इत्येव वयं वदामः चेत् ध्वंसभिन्नत्वं तु सर्वत्र वर्तते। ध्वंसभिन्नत्वं ध्वंसात् भिन्नं यत्किमपि भवितुमर्हति, घटपटादयः किमपि भवितुमर्हति। अतः अत्र ध्वंस अप्रतियोगित्वम् इत्यपि दलं दातव्यं भवति। इदानीम् अनित्यस्य लक्षणं किम् इति चेत् ध्वंसप्रतियोगित्वं प्रागभावप्रतियोगित्वं, ध्वंसप्रतियोगित्वम् अथवा प्रागभावप्रतियोगित्वम् अनित्यस्य लक्षणम्। ध्वंसस्य प्रतियोगित्वम् इत्युक्ते किम्? इदानीं घटाभावस्य प्रतियोगित्वं घटः इति अनित्यपदार्थः अस्ति। अथवा तत्र प्रागभावप्रतियोगित्वम्, इदानीं घटस्य सामग्री वर्तते परन्तु घटः न जातः, अग्रे घटः भविष्यति, इह घटो भविष्यति इति या प्रतीतिः वर्तते तदेव प्रागभावस्य प्रतियोगी इति। यः घटः भविष्यति इति प्रागभावः अस्ति। अनन्तरं यदा घटः उत्पद्यते तदानीं घटः प्रतियोगी भवति। अतः अनित्यलक्षणं घटपटादिषु अनित्यलक्षणं वर्तते, यतोहि घटपटादयः ध्वंसप्रतियोगित्वमपि घटपटादिषु वर्तते, प्रागभावप्रतियोगित्वं अपि घटपटादिषु वर्तते। अतः अनित्यपदार्थः इत्युक्ते ध्वंसप्रतियोगित्वम् अथवा प्रागभावप्रतियोगित्वम् इति अनित्यपदार्थस्य लक्षणं वक्तुं शक्यते। अस्तु, इदानीं समवायः इति अग्रिमपदार्थः। समवायः तु एकः, समवायस्य भेदाः नास्ति इत्यतः इति आह समवाय इति। समवायः एकः एव। समवायसम्बन्धः इति एकः सम्बन्धः नैयायिकैः स्वीक्रियते। समवायसम्बन्धः इति नित्यसम्बन्धः। समवायसम्बन्धः पञ्चसु स्थलेषु भवति। समवायसम्बन्धः अवयविनोः, जातिव्यक्त्योः, गुणगुणिनोः, क्रियाक्रियावतोः, नित्यद्रव्यविशेषयोः इति समवायः इति सम्बन्धः। यथा अत्र घटः वर्तते, घटः नीलरूपं वर्तते, नीलरूपम् इति गुणः वर्तते, घटः गुणी वर्तते, तर्हि गुणगुणिनोः समवायसम्बन्धः। तत्र रूपम् अथवा संख्या एतादृशं यत्किमपि अस्ति, गुरुत्वं लघुत्वम् एतत् सर्वं तत्र गुणाः सन्ति। गुणाः गुणिनी समवायसम्बन्धेन भवति। अनन्तरं जातिः,
घटत्वं पटत्वं घटत्वं घटे समवायसम्बन्धेन वर्तते पटत्वं पटे समवायसम्बन्धेन वर्तते जाति अपि च व्यक्ति अनयोः समवायसम्बन्धः क्रियाक्रियावतोः इदानीं घटः वर्तते घट्टे भ्रमणं जायते इति चिन्तयामः तर्हि भ्रमणम् इति क्रिया वर्तते तर्हि तादृशक्रिया अपि च भ्रमणक्रिया अपि च घटः क्रियावान् क्रियाक्रियावतोः समवायसम्बन्धः अनन्तरम् अवयविनोः इदानीं घटः वर्तते घटे कपालद्वयं वर्तते कपालद्वयम् अवयवरूपेण वर्तते अवयवः कपालद्वयम् अवयवी अस्ति घटः अनयोः समवायसम्बन्धः घटः कपालद्वये समवायसम्बन्धेन वर्तते अवयवी अवयवेषु समवायसम्बन्धेन वर्तते अनन्तरं नित्यद्रव्यविशेषयोः अपि समवायसम्बन्धः विशेषः वर्तते परमाणुषु आकाशादिषु सः विशेषः नित्यद्रव्ये परमाणुषु आकाशादिषु विशेषः समवायसम्बन्धेन वर्तते इति अत्र समवायः एकः एव इति नित्यसम्बन्धः समवायः इति अत्र उक्तं तदनन्तरम् अभावः इति अत्र उक्तम् अभावः चतुर्विधः प्रागभावः प्रध्वंसभावः अत्यन्तभावः अन्योन्याभावः इति अत्र अभावः चतुर्धा विभक्तः अस्ति प्रागभावः प्रध्वंसभावः अन्योन्याभावः अत्यन्तभावः प्रागभावः इत्युक्ते इदानीम् अत्र वाराणस्यां घटस्य निर्माणार्थं सामग्र्यः सन्ति मृत्तिका वर्तते जलं वर्तते कुम्भकारः अस्ति चक्रम् अस्ति सर्वमस्ति दण्डः अस्ति सर्वमस्ति इदानीं तर्हि तदानीं प्रतीतिः भवति घटः इह भविष्यति इति प्रतीतिः भवति इदानीं घटः नास्ति किन्तु भविष्यति एतादृशप्रतीतिः अत्र इदानीं घटाभावः प्रागभावः अस्ति घटस्य निर्माणस्य निर्माणात् पूर्वं यः भावः सः भावः प्रागभावः तदनन्तरं प्रध्वंसभावः इदानीं घटः नष्टः इदानीं घटः अस्ति तस्य उपरि दण्डः पतितः तर्हि घटः नष्टः तर्हि घटः ध्वस्तः घटः नास्ति इदानीं घटः नास्ति इति प्रतीतिः प्रध्वंसभावः पूर्वं प्रागभावे इदानीं घटः नास्ति किन्तु भविष्यति घटः ध्वस्तः इत्यत्र घटः नास्ति इदानीं घटः नास्ति स तु ध्वस्तः इति प्रतीतिः तदानीं प्रध्वंसभावः अत्यन्तभावः इत्युक्ते इदानीं घटः इदानीम् अत्र अस्ति परन्तु घटः इदानीम् अस्मात् प्रदेशात् अपसारितः तर्हि इदानीं यः घटाभावः प्रतीयते तादृशघटाभावः न भवति यदा घटः आनीतः यदा घटः आनीयते तदानीं घटाभावः नश्यति सः तादृशभावः अत्यन्ताभावः अन्योन्याभावः इत्युक्ते अत्र घटः पटः न खलु घटे पटस्य भेदः वर्तते घटः पटः न इति एतादृश अभावः पटाभावः घटे इति एतादृशप्रतीतिः एव तत्र अन्योन्याभावः इति वयं वदामः इति तत्र इदानीं विभागः पदार्थानां सर्वेषां विभागः इदानीं विभागः जातः ततः अग्रे साक्षात् द्रव्यस्य निरूपणं भवति तद् वयम् अग्रिमकक्षायां स्वीकुर्मः आं भगिनि एकवारं श्रोतव्यमस्ति तत्सर्वं नूतनः विषयः कोऽपि प्रश्नः अस्ति वा एकवारं श्रुत्वा अग्रिमकक्षायां पृच्छामि भगिनि एकवारम् अस्तु समीचीनं श्रोतव्यमस्ति यतोहि तत्र नूतनः विषयः अत्र स्थगनं कुर्मः वा रेकार्डिङ्ग् स्थगयामि वा स्थगयतु धन्यवादः नमस्कारः